येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीर्विरचिते श्रौत्रार्हन्ति च नैर्महर्षिधरहर्दिवं तौष्टूयमानोऽप्यगुणो विधुर्विजयतेतराम्। मित्राणि वयं कारकप्रकरणस्य पूर्वं वयं पूर्वकृदन्तप्रकरणस्य अभ्यासं कृतवन्तः। वयं जानीमः धातोः इत्यधिकारे प्रत्ययद्वयं तत्र भवति, प्रकारद्वयम्। एकं तु तिङ् प्रत्ययाः, अन्ये कृत् प्रत्ययाः इति धात्वधिकारे भवन्ति। तत्र कृदन्तप्रयोगाः क्रियाविशेषणम् इत्यपि उच्यते। तस्मिन् विषये वयं पूर्वं प्रतिपादितवन्तः। तत्र कृदन्तकृत्यप्रकरणम् अस्माभिः अधीतं। तदनन्तरं पुनः पूर्वकृदन्तप्रकरणमपि अस्माभिः अधीतं। तत्र ये जनाः पूर्वकृदन्तप्रकरणं यदा न श्रुतवन्तः तेषां कृते एक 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 विषयः अस्ति। यदा तत्र यूट्यूब् चानल् मध्ये कृदन्तकृत्यप्रकरणस्य पूर्वकृदन्तप्रकरणस्य सर्वे वर्गाः आरोपिताः सन्ति। ततः भवन्तः पूर्वकृदन्तस्य अवगमनं कर्तुं शक्नुवन्ति। तत्र 100 तेषु कृदन्तस्य भूमिका, कृदन्तकृत्यप्रकरणं, तदनन्तरं कृदन्तस्य पूर्वकृदन्तप्रकरणम् इति 100 वीडियोस् मध्ये सेल्फ एक्सप्लेनेटरी अस्ति। तत् भवन्तः द्रष्टुं शक्नुवन्ति। कारणं तत्र ये केचन जनाः, केचन छात्राः पूर्वं तेषु वर्गेषु अत्र न आसन् इति कृत्वा एषा सूचना। इदानीम् उत्तरकृदन्तप्रकरणे किञ्चित् विस्तरेण अहं प्रतिपादयामि। कारणं कानिचन सूत्राणि पूर्वकृदन्तप्रकरणे वयं पठितवन्तः, परन्तु भवन्तः तत्र न आसन् इति कृत्वा कुत्रचित् अहं विस्तरेण प्रतिपादयामि। पूर्वकृदन्तप्रकरणानन्तरं सत्वरम् उत्तरकृदन्तप्रकरणम् इति नास्ति अष्टाध्यायी सिद्धान्तकौमुद्यां। तन्मध्ये उणादिप्रकरणम् इति एकं प्रकरणमपि भवतां पुस्तके दृश्यते। यदा तत्र टेक्स्ट् मध्ये उणादिसूत्राणि इति कानिचन सूत्राणि सन्ति। तद् वस्तुतः शाकटायनस्य सूत्राणि इति कथयन्ति। अर्थात् शब्दव्युत्पत्तिनिमित्तं कानिचन सूत्राणि तत्र लिखितानि सन्ति। उणादिप्रत्ययाः इत्युच्यन्ते ते। उणादिप्रत्ययाः इत्युक्ते तत्र तस्मिन् गणे प्रथमसूत्रम् उण् इति सूत्रम् इति प्रत्ययः भवति। तस्मिन् गणे उण् इति प्रत्ययः भवति। तस्मात् उणादिप्रकरणम् इति उच्यते तस्य नाम। यदा तत्र कृ वा पा जी मि स्व दि सा ध्यशूभ्य उण् इति एकं सूत्रमस्ति। तदेव वस्तुतः उणादिप्रकरणस्य प्रथमं सूत्रम्। तत्र उणादिप्रकरणस्य प्रथमं सूत्रं तदस्ति। तस्मिन् विषये अहं भवताम् एकम् आश्वासनं ददामि। उत्तरकृदन्तप्रकरणानन्तरं उणादिसूत्राणां विषये वयम् अध्ययनं कुर्मः। उणादिविषयः वस्तुतः कुत्रचित् विश्वविद्यालयेषु अभ्यासक्रमे नास्ति। तेन कारणेन अहं तस्मिन् विषये किञ्चित् भवतां पुरतः उपस्थापयामि। एतत् उत्तरकृदन्तप्रकरणसमाप्त्यनन्तरम् उणादिसूत्राणाम् उणादिप्रक्रियाः कथं भवन्ति इति। उणादिसूत्राणां विषये द्विधा तत्र कल्पना अस्ति। तत्र यदा कृ वा पा जी मि स्व दि साध्य सु शुभ्य उण् इति एकं सूत्रमस्ति। तद् इदानीम् अहं तत्र दर्शयामि। परन्तु एतेन यदा का इति कृ धातोः उ भवति चेत्कारु, वा धातोः तत्र उ भवति चेत् पायु इत्यादि रूपाणि भवन्ति। तत्र एकैकस्य शब्दस्य तत्र सामान्यतः सर्वेपि शब्दाः धातुजाः इति तत्र कल्पना। धातोः एव सर्वाः शब्दाः निष्पन्नाः इति तत्र कल्पना अस्ति। तर्हि करोति इति कारुः, शिल्पी इति तत्र अर्थः। तर्हि एवमेव तत्र शब्दाः निष्पन्नाः सन्ति। तेषां विषये वयं यदा समयः भवति
उत्तर यदा उणादिप्रकरणस्य अभ्यासकालः भवति तस्मिन् काले वयं तस्मिन् विषये पठामः इति अहं पश्यामि। तस्मात् साक्षात् उत्तरकृदन्तविषये इदानीम् अस्माकं चर्चा आरभते। तत्र अहं भवतां पुरतः एवं स्क्रीन् शेर् करिष्यामि। तत्र एवमस्ति, उत्तरकृदन्तप्रकरणम् इति इदं प्रकरणम्। एतस्य प्रकरणस्य नाम उत्तरकृदन्तप्रकरणम् इति अस्ति। पूर्वकृदन्तप्रकरणं जातम् इति कृत्वा उत्तरकृदन्तप्रकरणम् इति अस्ति। तत्र कानिचन सूत्राणि आरम्भे सन्ति, उणादिविषयकसूत्राणि सन्ति। उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः दाशगोघ्नौ संप्रदाने इति चत्वारि सूत्राणि तत्र सन्ति। भीमादयो अपादाने ताभ्यामन्य आमन्यत्रोणादयः इति तत्र एतावत् पर्यन्तं तत्र अस्ति। एतावन्ति सूत्राणि एतत् पाणिनेः सूत्राणि, परन्तु उणादिप्रत्ययसम्बन्धीनि सूत्राणि सन्ति एतानि। तस्मादेव एतेषां सूत्राणां विवरणम् अहं सद्य न करोमि। एतेषां सूत्राणां विवरणं यदा उणादिप्रत्ययानां वयम् अभ्यासं कुर्मः तस्मिन् समये एतेषां सूत्राणाम् अहं विवरणं करिष्यामि। सद्यस्थितौ एतानि सूत्राणि स्किप् कृत्वा वयम् अग्रे मम एवमस्ति, एतस्मात् सूत्रात् वयम् अग्रे गच्छामः इति मम चिन्तनमस्ति। अर्थात् अत्र अर्थात् एतस्मिन् प्रकरणे प्रथमं सूत्रं भवति तुमुन्वलो क्रियायां क्रियार्थायाम् इति। तुमुन्नन्तप्रत्ययः, तुमुन् प्रत्ययविधायकसूत्रमस्ति अस्मिन् प्रकरणे प्रथमं। तस्मात् वयम् आरम्भं कुर्मः इति अहं पश्यामि। तत्र एवमस्ति, भवन्तः जानन्ति, यदा गतप्रकरणे वयं बहून् प्रत्ययान् वयं दृष्टवन्तः। तत्र कृत्यप्रत्ययाः सन्ति, तदनन्तरं पूर्वकृदन्त नन्ति ग्रहि पजादिभ्यो लुणिन्यचः इत्यादि भिन्न प्रत्ययाः तत्र धातुभ्यः आगताः सन्ति। तर्हि तान् विहाय केचन प्रत्ययाः अत्र प्रतिपादिताः सन्ति। अत्र मुख्यतः तुमुन् इति प्रत्ययविषये विचारः भवति। अनन्तरं नुल् इति प्रत्ययविषये विचारः भवति। खञ् प्रत्ययविषये विचारः भवति। अच्, अप्, तिन्, त्व अनन्तरं ल्यप् एतेषां प्रत्ययानां विषये अत्र मुख्यतः अत्र चर्चाविषयाः एते भवन्ति। के प्रत्ययाः? तुमुन्, नुल् प्रत्ययः, तुमुन् प्रत्ययः, नुल् प्रत्ययः, अनन्तरं खञ् प्रत्ययः, अच् प्रत्ययः, अनन्तरम् अप् प्रत्ययः, तिन् प्रत्ययः, अनन्तरं त्वा इति प्रत्ययः। एतेषां प्रत्ययानां सामान्यतः अत्र चर्चा भवति। तत्र एकैकस्य प्रत्ययस्य कस्मिन् अर्थे प्रयुज्यते इति वयं पश्यामः। सामान्यतः भवन्तः जानन्ति, सामान्यतः कृत् प्रत्ययाः कर्तरि भवन्ति। कर्तृर्थे कृत् प्रत्ययानां प्रयोगः भवति। कर्तरि कृत् इति सूत्रमपि वयं स्मरामः। परन्तु विशेषसन्दर्भेषु अन्येषु कारकेषु अपि कृत् प्रत्ययानां प्रयोगः तु भवत्येव इत्यपि वयं जानीमः। तदाधारेण कः प्रत्ययः कस्मिन् अर्थे प्रयुज्यते, अनन्तरं कथं तस्य रूपनिष्पत्तिः भवति इति वयम् अत्र चर्चां कुर्मः। तत्र प्रथमं सूत्रमस्ति तुमुन्वलौ क्रियायां क्रियार्थायाम् इति सूत्रमस्ति। तत्र क्रियायां तुमुन्वलौ इति तत्र विवरणमस्ति। तत्र वयं पश्यामः, इदानीं वयं सिद्धान्तकौमुदीतः तत्र पश्यामः। तत्र सिद्धान्तकौमुद्या भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति खलु? आचार्य। तत्र एवमस्ति, एकक्षणम्। तत्र एवमस्ति 3 तुमुन्वलौ क्रियायां क्रियार्थायाम् इति प्रथमं सूत्रं। ततः अस्माकम् अद्यतनवर्गस्य आरम्भः। तुमुन्वलौ इति अस्ति। तुमुन् इति एकः प्रत्ययः, नुल् इति अपरः प्रत्ययः, तदेव तुमुन्वलौ इति अस्ति। तुमुन्वलौ इति प्रत्ययद्वयं। तुमुन् इति एकः प्रत्ययः, नुल् इति अपरः प्रत्ययः, तदेव तुमुञ्च नुल्च तयोः इतरेतरयोगद्वन्द्वः इति तुमुन्वलौ इति अस्ति। प्रथमा द्विवचनमस्ति अत्र। सर्वेषां शब्दानां परिचयं यथा पूर्वं वयं कारके दृष्टवन्तः तद्वदेव शब्दानां परिचयः तु
भवत्येव तत्र तुमुन्वलौ इति अस्ति। तदनन्तरं क्रियायाम् इति द्वितीयः शब्दः। क्रियायाम् इत्युक्ते सप्तमी एकवचनं। तदनन्तरं क्रियार्थायाम् इति सप्तमी एकवचनं। तत्र क्रिया क्रिया अर्थः क्रिया अर्थः अर्थः इत्यस्य आशयः प्रयोजनम् इति आशयः। अत्र क्रियार्थता क्रियार्थः इत्युक्ते क्रिया अर्थः यस्याः सा। अर्थः इत्यस्य अत्र आशयः अस्ति प्रयोजनम्। अर्थात् एकस्याः क्रियायाः कृते अपरा क्रिया अथवा एकं प्रयोजनं निमित्तीकृत्य एकां क्रियां करोति इति क्रियार्था क्रिया इत्युच्यते। तदेव क्रियार्था क्रिया इत्युक्ते। अर्थात् एकं प्रयोजनं तत्र भवति, अपरक्रियायाः निमित्तम् अन्या क्रिया क्रियते, तर्हि तत् क्रियार्था क्रिया इत्युच्यते। क्रिया अर्थः अर्थः इत्युक्ते प्रयोजनं, क्रिया अर्थः अथवा प्रयोजनं यस्याः सा इति क्रियार्था, तस्याम् इति क्रियार्थायाम् इति सप्तमी एकवचनं। तर्हि पदत्रयं तुमुन्वलौ क्रियायां क्रियार्थायाम् इति अस्ति। अत्र अनुवृत्ति अस्ति कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते। कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते। तत्र अनुवृत्ति अस्ति कृत् प्रत्ययस्य कृत् इति शब्दस्य संज्ञायाः तत्र अनुवृत्ति अस्ति। तर्हि तत्र कृत् इति अनुवर्तते। अनुवृत्त्य तत्र एते सर्वे अधिकाराः यथा पूर्वं तद्भवन्तः नवीनाः ये भवन्ति ते जानन्तु। एतत् कृतन्तप्रकरणम् उत्तरकृतन्तप्रकरणम् एतेषु अधिकारेषु भवति। प्रत्ययः परश्च आद्युदात्तश्च धातोः भविष्यति। एतेषु अर्थेषु एतेषां सर्वेषां तत्र किमस्ति, एतेषां सर्वेषां तत्र अधिकारः अस्ति। अधिकारसूत्रमस्ति। अधिकारसूत्राणां तत्र प्रवृत्तिः अस्ति। तत् वस्तुतः मया पूर्वमपि प्रतिपादितमस्ति। एते सर्वे अधिकाराः भवन्ति। अत्र प्रत्ययविषयः भवति, परः भवति, धातोः परः भवति, आद्युदात्तत्वं भवति। धातोः इत्यस्य अधिकारे एव कृत्प्रकरणं पूर्णं चलति। धातोः इत्यधिकारे एव कृत्प्रकरणं पूर्णम्। अनन्तरं भविष्यत्यर्थे एतत् सर्वं तत्र भवति अधिकाररूपेण। तत्र क्रियार्थायां क्रियायाम् उपपदे धातोः भविष्यति काले तुमुन्वलौ प्रत्ययो भवतः इति तत्र सूत्रस्य अर्थः। क्रियार्थायां क्रियायाम् उपपदे धातोः भविष्यति काले तुमुन्वलौ प्रत्ययः भवतः इति अस्ति। तस्य आशयः कः अस्ति, यदा एका क्रिया एकस्याः क्रियायाः प्रयोजननिमित्तम् अर्थात् एकस्याः क्रियायाः सिद्धिनिमित्तम् अपरा क्रिया यदि क्रियते, क्रियाद्वयं, यदा उदाहरणाय अत्र पश्यतु, भोक्तुं व्रजति इति अस्ति। भोक्तुं व्रजति इति तत्र अस्ति। एकम् उदाहरणं तत्र पश्यतु काशिकायां। भोक्तुं व्रजति इत्यत्र व्रजति इति क्रिया अस्ति। व्रजति इति क्रिया, गच्छति, व्रजति गच्छति इत्यर्थः। किमर्थं गच्छति? भोजनक्रिया निमित्तं गच्छति। अर्थात् गमनस्य प्रयोजनं किमस्ति? गमनस्य प्रयोजनमस्ति भुनक्ति इति, अर्थात् भोजनं करोति इति प्रयोजनमस्ति। अर्थात् भोजनक्रिया निमित्तं व्रजनक्रिया, भोजनक्रिया निमित्तं व्रजनक्रिया, सा एव क्रियार्था क्रिया इत्युक्ते अत्र व्रजति इति क्रिया इदानीं कीदृशी क्रिया अस्ति? क्रियार्था क्रिया जाता। अर्थात् व्रजति इत्यस्य प्रयोजनमस्ति किम्? अपरा क्रिया, भुजधातोः क्रिया, भुजधातु। तस्मात् भोक्तुं व्रजति इति भवति। भोक्तुं व्रजति इत्युक्ते तत्र स्पष्टं, तत्र व्रजनक्रिया इति अस्ति। तत्र व्रजति इति क्रिया क्रियार्था क्रिया, क्रियार्था क्रिया इति उच्यते। क्रियार्था क्रिया इत्युक्ते तत्र एकस्याः क्रियायाः कृते अपरा क्रिया भवति। तदेव क्रियार्थायां क्रियायाम् उपपदे। अत्र पश्यतु, अत्र शब्दद्वयं भोक्तुं व्रजति। व्रजति इति क्रियार्था क्रिया अस्ति। कस्याः क्रियायाः कृते एषा क्रिया? भोक्तुं, भोजनक्रियायाः कृते वचति। तर्हि अत्र भुजधातोः तुमुन् प्रत्ययः भवति, भोक्तुम् इति रूपं भवति।
तदेव तत्र सिद्धान्तकौमुद्यामपि एवमस्ति। क्रियार्थायां क्रियायाम् उपपदे भविष्यत्यर्थे धातोः एतौ स्तः। अत्र भविष्यदर्थः अपि अस्ति। क्रियार्थायां क्रियायां भविष्यत्यर्थे, क्रियार्थायां क्रियायाम् उपपदे भविष्यत्यर्थे। कारणम् इदानीं याति, इदानीं गच्छति, इदानीं व्रजति, तर्हि अपरा क्रिया भविष्यदर्थे अस्ति। अर्थात् इदानीं वर्तमानकालः व्रजति। किमर्थं व्रजति? भोक्तुं व्रजति। तर्हि भोजनक्रिया कस्मिन् काले भवति? स भविष्यत्काले भवति। तदेव भविष्यदर्थे भवति इति। भविष्यति, भविष्यत्यर्थे धातोः एतौ स्तः इति। अत्र नियमः एवं नास्ति। सर्वेभ्यः धातुभ्यः तुमुन् प्रत्ययः भवति। कृदन्तप्रकरणस्य वैशिष्ट्यं नाम केचन प्रत्ययाः निश्चित केचन प्रत्ययाः धातवः निश्चिताः सन्ति, तेभ्यः भवन्ति। केचन प्रत्ययाः सर्वेभ्यः धातुभ्यः भवति। तर्हि तुमुन् अनन्तरं न्वल्, एतौ द्वौ अपि प्रत्ययौ तत्र कीदृशौ? एतौ द्वौ अपि प्रत्ययौ सर्वेभ्यः भवति। इत्युक्ते तत्र एतत् नास्ति। किं नास्ति? तत्र एतेभ्यः एव भवति इति नास्ति। तत्र सर्वेभ्यः प्रत्ययेभ्यः, सर्वेभ्यः धातुभ्यः तौ प्रत्ययौ भवतः इत्यर्थः। तर्हि तत्र एवं तस्य नियमः एवमस्ति। तर्हि एतदनन्तरं वयम् इदानीं सामान्यतः भवन्तः एतस्य विवरणं ज्ञातवन्तः इति मन्ये। तर्हि तत्र वयम् अग्रे गच्छामः। अग्रे वयम् एतस्य प्रयोगं पश्यामः, कथम् एतस्य रूपसिद्धिः भवति, तुमुन्नन्तशब्दानां रूपसिद्धिः कथं भवति इति विषये वयम् इदानीं पश्यामः। अस्माकं हस्ते अस्ति इदानीं कः शब्दः? इदानीम् अत्र दत्तमस्ति, तत्र कृष्णं द्रष्टुं याति इति अस्ति उदाहरणं सिद्धान्तकौमुद्याः। उदाहरणानि वयं सिद्धान्तकौमुद्याः पश्यामः। कृष्णं द्रष्टुं याति इति अस्ति। तत्र याति इति अस्ति, याति इति गच्छति। किमर्थं गच्छति? द्रष्टुं गच्छति। कं द्रष्टुं गच्छति? कृष्णं द्रष्टुं गच्छति। तत्र द्रष्टुम् इति तत्र किमस्ति? द्रष्टुम् इति तत्र क्रियापदं तुमुन्नन्तं। याति इति क्रिया। गच्छति, याति, गच्छति। किमर्थं गच्छति? द्रष्टुं गच्छति। तर्हि कं द्रष्टुं गच्छति? कृष्णं द्रष्टुं गच्छति। तर्हि अत्र याति इति क्रिया कीदृशी क्रिया? क्रियार्था क्रिया। अर्थात् याति इति दर्शनार्था क्रिया अस्ति। याति अत्र दर्शनम् इति प्रयोजनं, तदर्थं याति इति क्रिया। तर्हि अत्र याति इति क्रिया कीदृशी? क्रियार्था क्रिया। तर्हि द्रष्टुम् इति रूपसिद्धिः। द्रष्टुम् इति रूपसिद्धिः कथं भवति? अत्र धातुः अस्ति। कः धातुः अस्ति? अत्र दृश धातुः अस्ति। दृश धातु, अहं धातुमपि अत्र दर्शयामि। अत्र मूलधातुः अस्ति दृश धातु। दृशिर् प्रेक्षणे इति धातु। दिशिर् प्रेक्षणे इति धातुः अस्ति। अत्र भवन्तः द्रष्टुं शक्नुवन्ति। तस्य सिद्धरूपं तु भवन्तः जानन्ति। पश्यति पश्यतः पश्यन्ति, पश्यसि पश्यतः पश्यत इति सिद्धरूपं भवति। तत्र एतेषां यदाष्टाध्यायी.com मध्ये भवन्तः एतत् पूर्णम् एतस्य दशलकारान् अपि भवन्तः द्रष्टुं शक्नुवन्ति, अनन्तरं यदा पठितुमपि शक्नुवन्ति। तर्हि एकैकस्यापि धातोः पूर्णलकारेषु कथं रूपाणि भवन्ति इति वयम् अत्र अष्टाध्यायी.com मध्ये धातुपाठः इति भागं गत्वा तत्र पश्यन्ति चेत् अवगन्तुं शक्नुवन्ति। तत्र पश्यतु, इदानीं दृशधातु। दृशधातोः अर्थः कः अस्ति? प्रेक्षणे इति अर्थः अस्ति। दृशधातु प्रेक्षणार्थे अस्ति। तर्हि तत्र दृशधातु इदानीं वयं प्रक्रियां पश्यामः। दृशधातोः कथं तत्र एतद् भवति इति वयं पश्यामः। तत्र पश्यतु, दृशधातु दृशधातु वयं जानीमः। दृशधातु प्रेक्षणार्थे, अत्र दृशधातु क्रियार्था क्रिया अस्ति। कृष्णं द्रष्टुं याति इत्यत्र दृशधातु तत्र क्रियार्था क्रिया अस्ति इति कृत्वा तत्र दृशधातोः कः प्रत्ययः भवति? एकम् उदाहरणम् अहं पूर्णरूपेण दर्शयामि, तदनन्तरं पुनः वयं तस्य आवश्यकता अनुसारं पश्यामः। यदा पश्यतु, दृशधातोः तुमुन् इति प्रत्ययः भवति। दृशधातोः तुमुन् इति प्रत्ययः भवति चेत् तत्र पुनः तत्र अनुबन्धानां लोपः भवति। तत्र अनुबन्धाः के सन्ति? नकारः अस्ति। नकारस्यापि लोपः भवति। अनन्तरं पुनः
उकारस्यापि लोपः भवति, अर्थात् उपदेशे अचनुनासिक इति उकारस्यापि लोपः भवति। तर्हि तत्र शिष्येत, किं शिष्येत? तुम् इति शिष्येत, तुम् इति शिष्येत, रैट्। तर्हि दृश तुम् इति अस्ति। दृश तुम् इति स्थिते तत्र एकं सूत्रमस्ति। तत्र तत्र एवमस्ति, एकं सूत्रमस्ति, सृजि दृशोर्झल्यमकिति इति एकं सूत्रमस्ति। भवन्तः कदाचित् जानीयुः, कदाचित् न जानीयुः, परन्तु अहम् एकवारं दर्शयामि। एतदेकं कारणं दृ इति अस्ति खलु, तद् द्रष्टुम् इति तस्य परिवर्तनं भवति। अन्यथा दृश धातुः अस्ति, दृ इति द्रा इति भवति। तर्हि किं सूत्रमस्ति तत्र? एकक्षणं, किं सूत्रमस्ति? सृजि, सृजि, आं दर्शयामि। सृजि एतत् सूत्रमस्ति, पश्यतु। सृजिदिशोर्झल्यमकिति इति सूत्रमस्ति। सृजिदिशोर्झल्यमकिति इति एकं सूत्रमस्ति। तेन किं भवति? सृज अनन्तरं दृश, झल् प्रत्याहारे परे तत्र किं भवति? अम् इति एकः आगमः भवति। अम् इति आगमः भवति। कस्य आगमः भवति? अम् इति आगमः भवति। कस्मात् भवति? सृज धातोः, दृश धातोः। अति कित् प्रत्ययः परे नास्ति चेत्, अकिति इति अस्ति। कित् प्रत्ययः परे नास्ति चेत् इति अर्थात् सृज धातु, दृश धातु, एतेभ्यः धातुभ्यः किं भवति? अम् इति आगमः भवति। कदा? तत्र अम् इति आगमः भवति झल् प्रत्याहारे परे इति अस्ति। झल् प्रत्याहारे परे, अत्र झल् प्रत्याहारः परे अस्ति। झल् झपञ्ज घटदश् जपघटदश् तपझटदश् चटतप कपै षष्ठसरे हल्, अत्र तु तकारः अस्ति। तर्हि तत्र किमस्ति? दृशधातोः झल् प्रत्याहारः परे अस्ति चेत् तत्र मित् आगमः भवति। मित् आगमः कुत्र भवति? एतत् दृशधातोः कुत्र भवति? तत्र मित् आगमः भवति, तत्र मकारः अन्तिम अच् अस्ति, तर्हि मित् अस्ति, मित् आगमः अस्ति, मकारः इत् भवति। मकारः दृश इत्यत्र अम् इति आगमः, तत्र दर्शयामि, तत् अम् इति आगमः एतस्मात् भवति। अम् इति आगमः, रैट्। परन्तु अम् आगमः अत्र कुत्र भवति इति प्रश्नः। दृशधातोः अम् इत्यस्य विशेषतः मित् अस्ति। मित् अस्ति चेत् तत् कथं भवति? मितजो अन्त्यात् परः इति अस्ति। मितजो अन्त्यात् परः, मितजो अन्त्यात् परः इति नियमानुसारं अन्तिम अच्युतः पूर्वं भवति। अन्तिम अच्युतः पूर्वं किं भवति? अन्तिम अच्युतः पूर्वं अम् इति आगमः भवति। अत्र दृशधातु, दृशधातोः अन्तिम अच् नाम किमस्ति? वयं किञ्चित् पश्यामः, किञ्चित् विश्लेषणं कुर्मः। तदनन्तरं द्वितीयः वर्णः कः अस्ति? अत्र द अस्ति, तदनन्तरं तत्र एतदस्ति, रैट्। पश्यतु, दृ इति, अनन्तरं श इति अस्ति। एवं दृशधातु अस्ति अत्र। एतदस्ति खलु दृशधातु। दृशधातु इत्युक्ते द अस्ति, अनन्तरं ऋ अस्ति, अनन्तरं श अस्ति, रैट्, इति दृश भवति। इदानीम् अत्र अस्मिन् दृश इत्यत्र अन्तिमस्वरः नाम ऋ अस्ति। अन्तिमस्वरः नाम ऋ अस्ति। तर्हि तस्मात् पूर्वं भवति अम् इति आगमः। अम् इति आगमे मकारः इत् अस्ति। मकारः इत् अस्ति चेत् तत्र किं भवति? द अनन्तरं एवं भवति। पश्यतु, द अनन्तरम् अ भवति, अमागमः जातः। द अनन्तरम् अमागमः जातः। तदनन्तरं भवन्तः जानन्ति तुमुन् इति तु अत्र तुम् इति तु अस्ति, तुम् इति तु अस्ति एव, तुम् इति अत्र अस्ति। तर्हि एवं भवति दृश तुम् इति। तर्हि पूर्वोक्त सृजिदिशोर्झल्यम अकमिति इति सूत्रेण तत्र अम् आगमः भवति। अम् आगमः भवति चेत् तत्र द आ ऋ श
तुम् इति प्रत्ययः भवति। तदनन्तरम् अग्रे किं भवति इति वयं पश्यामः। तर्हि तत्र एवं भवति। तर्हि इदानीं किं जातं? द आ ऋ इति भवति। द क्षम्यतां तत्र एवं भवति। मिदचो अन्त्यात् परः अस्ति। अहं पूर्वं मम मुद्रणदोषः जातः। एवं भवति। मुद्रणदोषः जातः। अहं प्रथमम् अकारस्य मुद्रणं कृतवान्। द र आ श तुम् इति भवति। तर्हि अग्रे गत्वा किं भवति? इदानीं एतत् द र इति एक्चुअली ये र नहीं है। एक्चुअली एतत् किं भवति? एक्चुअली अयमस्ति र नास्ति वस्तुतः। एकक्षणम् एवमस्ति। एतत् एवमस्ति दृ इति अस्ति। दृ इति अस्ति। हाँ, तर्हि पश्यतु अत्र ऋ भवति, द अनन्तरं तत्र दृ इति भवति, ऋ भवति, तदनन्तरं पुनः अत्र एतद् मिलित्वा किं भवति? द द्र श इति भवति। द्रश् भवति। एकक्षणं द्र अनन्तरं श एतद् भवति। पश्यतु एवं भवति। द्रश् इति भवति, अनन्तरं तुम् भवति। रैट्? एवं भवति। दृश्य तुम् इति भवति। तर्हि इदानीं किं किम् अभवत्? एकवारं पुनः पश्यामः। तत्र दृश्य तुम् इति अस्ति। अम आगमः भवति। अम आगमानन्तरं तत्र किं भवति? तत्र अन्त्य अच् अवयवः भवति। दृ अश् इति भवति। यण आदेशः भवति। एक स्टेप् अहं खादितवान्। अहं ऋ कृत्वा तदा इदानीम् एकं पश्यामः। एकक्षणं तत्र कः वर्णः भवति? रैट्। ऋ प्लस् आ। तत्र इतोपि एक इतोपि भवति। ऋ यणादेशः। अनन्तरं पुनः किं भवति? आ अनन्तरं अनन्तरं तुम्। रैट्। इदानीं करेक्ट् अस्ति। तर्हि इदानीं मिलित्वा द्रश् तुम् इति जातं। रैट्? किञ्चित् कथं भवति? द्रश्य तुम् इति जातं चेत् तस्मात् किं भवति? तत्र वयं ये पूर्वं पठितवन्तः, पूर्वकृतन्तप्रकरणे ये आसन् ते जानन्ति। तत्र शकारः अन्ते भवति। तस्य शकारस्य स्थाने तत्र षकारादेशः भवति। शकारस्य स्थाने षकारादेशः भवति। सूत्रं किमस्ति? एकं सूत्रमस्ति। एवमस्ति। भ्रश्च इति तत्र सूत्रं भवति। एतत् सूत्रं भवतां पुरतः अस्ति। व्रश्च भ्रश्च सृज मृज यज राज भ्राज शशां शः इति। अन्ते यस्य अन्ते षकारः भवति। षकारान्तशब्दानां झल् प्रत्याहारे परे अन्यत् त्यजतु। इदानीं प्रश्च भ्रश्च इति त्यजतु। अस्माकम् अत्र किं द्रष्टव्यम्? अस्माकं धातुः अस्ति दृश्। अन्तिमवर्णः षकारः। तत्र षकारात् परं यदि झल् प्रत्याहारस्य वर्णः भवति तर्हि तत्र किं भवति? तत्र षकारस्य स्थाने षकारादेशः भवति एतेन सूत्रेण। एतद् भवन्तः नोट् कर्तुं शक्नुवन्ति। किमस्ति? भ्रश्च भ्रश्च सृज मृज यज राज भ्राज शशांशः इति सूत्रम्। एतद् वस्तुतः कदाचित् भवतां मनसि एकः विचारः इदानीं स्यात्, अरे महोदय, भवान् उत्तरकृदन्तप्रकरणं पाठयति, परन्तु इदानीम् अनावश्यकं बहूनां सूत्राणां विवरणम् अत्र करोति इति। वस्तुतः एतस्य समस्यायाः कारणं किमस्ति इत्युक्ते, वस्तुतः कृदन्तप्रकरणमिति सिद्धान्तकौमुद्याम् अन्तिमं प्रकरणमस्ति।
एतत् सर्वं पूर्वं पठितसूत्राणि सन्ति इति कल्पना। तेन कारणेन भवताम् अध्ययनं कदाचित् जातं स्यात्, कदाचित् न जातं स्यात्, परन्तु सिद्धान्तकौमुदी टेक्स्ट् मध्ये यदा यदा इदानीं वयं रघुवंशं पठामः तर्हि तस्य अन्तिमसर्गं पठामः चेत् पूर्वतनकथाः जानाति इति एव तस्य आशयः खलु। यदि पूर्वतनकथाः न जानाति चेत् मध्ये मध्ये वक्तव्यं भवति, दिलीपः इति आसीत् कश्चन, तस्य पत्नी सुदक्षिणा आसीत् इति अन्ते अन्तिमसर्गे मया वक्तव्यं भवति। किमर्थं? तद् भवन्तः न जानन्ति इति कृत्वा। तस्मादेव कुत्रचित् अहं पूर्वसूत्राणां विवरणं करोमि। एतद् दृष्ट्वा भवता डेस्पिरेट् न भवितव्यं, कारणम् एतद् भवतां किञ्चित् दौर्भाग्यं, भवन्तः पूर्वं न पठितवन्तः इति कारणेन। तस्मात् अहं भवतां मित्रो भूत्वा मित्रभावनया एतत् सर्वं वदन्नस्मि, न तु शत्रुभावनया वदन्नस्मि। तत्र भवन्तः शत्रुवत् एतत् न स्वीकुर्वन्तु, किञ्चित् मित्रवत् एतत् स्वीकुर्वन्तु, अन्यथा आदौ एव व्याकरणं कठिनम्। इदानीं भवान् एतत् कठिनतरं करोति इति न चिन्तयतु। अहं सरलतमं कर्तुं मम प्रयासः, कारणं भवतां पूर्वाभ्यासः नास्ति इति पूर्वम् अभ्यस्तानां सूत्राणां विवरणम्, अभ्यस्तानां येषां केषाञ्चित् अनभ्यस्तानां च उभयोरपि एतद् लाभाय भवति इति। अत्र शकारान्तधातोः तत्र किं भवति? शकारान्तविषयः। तर्हि शकारस्य स्थाने कः आदेशः भवति? षकारादेशः भवति। राइट, षकारादेशः भवति। द्रश अनन्तरं तुम् इति भवति। एवं भवति। तत्र पश्यतु, द्रश तुम् इति तिष्ठति चेत् तत्र एकः नियमः अस्ति। तत्र किं भवति? ष्टुनाष्टुः इति वयं जानीमः। ष्टुनाष्टुः इति एकः सन्धिनियमः अस्ति। यदा षकारटवर्गाभ्यां परं षकारटवर्गाः भवन्ति चेत् तस्य स्थाने षकारटवर्गौ स्तः इति सिद्धान्तकौमुद्यां भवन्तः जानन्ति। तद् किमस्ति? सन्धिसूत्रमस्ति। सन्धिसूत्रे ष्टुनाष्टुः इति सन्धिसूत्रं तत् प्रसिद्धमस्ति इति कृत्वा अहं तस्य इदानीं तद् न दर्शयामि। तर्हि द्रश इत्यस्य स्थाने इदानीं द्रश तुम् इत्यस्य स्थाने तत्र किं भवति? इदानीं किमस्ति? द्र अनन्तरं ष अनन्तरम् इति द्रश इति तु अस्ति एव। द्रश इति तु अस्ति एव अत्र। द्रश अनन्तरम् इदानीं किं भवति? टु भवति, अर्थात् तकारस्य स्थाने टकारः। तर्हि एवं भवति द्रष्टुम् इति। एतत् मिलित्वा इदानीं किं भवति? द्रष्टुम् इति भवति। तत्र एवं रूपं भवति। किं भवति? पुनरेकवारं पश्यामः। द्रष्टुम् इति रूपं। इदानीं भवतः पश्यतु, एवं रूपस्य स्थितिः अस्ति। द्रष्टुम् इति अस्ति। अत्र पश्यतु, एवं दृशधातोः तुमुन् इत्यस्य तत्र प्रकरणम् आरब्धं। दृशतुम् तत्र आ इति आगमः, अनन्तरं द र आ श तुम् इको एणचि इति यणादेशः। द र आ श तुम् द्रश तुम्, अनन्तरं तत्र शकारस्य स्थाने व्रश्च इति सूत्रेण शकारादेशः। द्रश तुम्, तकारस्य स्थाने टकारः। द्रष्टुम् द्रष्टुम् इति रूपं भवति। इति सामान्यतः एतत् प्रातिपदिकमस्ति, रूपं नास्ति, एतत् प्रातिपदिकमस्ति। एतत् प्रातिपदिकं। किञ्चित् सन्देहः वर्तते। पृच्छतु। तत्र तुमुन् इत्यत्र तु इत्यस्य उकारस्य इत्संज्ञा अनुबन्धलोपस्य प्रसक्तिः भूत्वा अपि न भवति इत्युक्ते तत्र न विभक्तौ तुस्मः इति द्रष्टव्यं वा इति। किमिति? तुमुन् इति प्रत्यये तत्र मु इति तत्रापि उकारः अस्ति, तु इति तत्रापि उकारः अस्ति खलु। न विभक्तौ तुस्मः इत्यस्य अनेन सह कोऽपि सम्बन्धः नास्ति। एकं तु सः न विभक्तौ तुस्मः इति विभक्तिप्रत्ययानां विषयः तत्र अस्ति, एकः मुख्यः विषयः। अत्र विभक्तिप्रत्ययः इति विषयः नास्ति। अत्र विभक्तिप्रत्ययस्य विषयः एव नास्ति खलु। तुस्मः इति कुत्र भवति? अत्र तुमुन् प्रत्ययः, अयं कृत् प्रत्ययः, अयं तु विभक्तिप्रत्ययः तु नास्ति।
विभक्तिप्रत्ययेषु सः नियमः। अनन्तरं तु इति तवर्गः इत्युच्यते। तत्र उकारस्य प्रयोगः किमर्थं? तु इति किमर्थं तत्र दर्शयति? तु इति तवर्गः सकारः मकारः इति दर्शयितुं तुस्माः इति प्रयोगः। अनन्तरं तत्तु विभक्तिविषये अस्ति। यदा उदाहरणाय यदा शस् इति प्रत्ययः भवति तर्हि सकारस्य तत्र लोपः इत्संज्ञा लोपः न भवति इति दर्शयितुम्। अन्यत् किमपि तत्र नास्ति। विभक्तौ इति उभयत्रापि भवितुमर्हति। कृत्प्रत्ययानां विषये अपि भवति, तिङ्प्रत्ययानां विषये अपि भवति। कृत्प्रत्ययाः तत्र तु न अन्तर्भूताः। तेन कारणेन न विभक्तौ तुस्माः इति सूत्रस्य अत्र प्रसक्तिरेव अत्र नास्ति। धन्यवादः महोदय, अवगतम्। अस्तु। परन्तु मम सन्देहः तु पुनः मु इत्यत्र केवलं मु इत्यत्र उकारः उपदेशजन्नासिक इत्यनेन भवति खलु। तर्हि तु इत्यस्य तत्र उकारस्य प्रसक्तिः अस्ति वा, नो चेत् केवलं विवक्षायाम् अस्ति इति कृत्वा तुम् इत्येव पूर्णं स्वीकर्तव्यं वा इति? प्रतिज्ञानुनासिक्याः पाणिनीयाः अवगतं इति एकः महोदय। नियमः। प्रतिज्ञानुनासिक्याः पाणिनीयाः। पाणिनिना ऋषिणा तत्र मकारोत्तर उकारस्यैव अनुनासिकत्वं कृतमस्ति। तकारोत्तर उकारस्य अनुनासिकत्वं नास्ति। उभयत्रापि चिह्नितं नास्ति, चिह्नं तु नास्ति एव। तुमुन् इत्यत्र मकारोत्तर उकारस्यापि तत्र अनुनासिकचिह्नं नास्ति, तकारोत्तर उकारस्यापि अनुनासिकचिह्नं नास्ति। परन्तु कथं तर्हि अनुनासिकसंज्ञा तत्र अस्ति इति वयम् अवगच्छामः। प्रतिज्ञानुनासिक्याः पाणिनीयाः। पाणिनीयशिक्षाः एवमेव प्रतिज्ञाताः। पूर्वमेव तत् परम्परया तद्भवति, तत्र लेखनस्य आवश्यकता नास्ति। तर्हि तुमुन् इति प्रत्यये मकारोत्तर उकारस्य अनुनासिकसंज्ञा अस्ति, तकारो उत्तर उकारस्य अनुनासिकसंज्ञा नास्ति। धन्यवादः महोदय, अवगतम्। तर्हि अग्रे गच्छामः। तत्र द्रष्टुम् इति अस्ति। विषयः समाप्तः नास्ति, एतत् केवलं प्रातिपदिकम् अस्ति। प्रातिपदिकम् अस्ति इति कृत्वा तत्र किं भवति? प्रातिपदिकम् अस्ति इति कृत्वा तत्र तस्मात् किं भवति? सुप्रत्ययः भवति। एक उदाहरणाय सुप्रत्ययं स्वीकुर्मः। प्रथमा एकवचनं, प्रथमा एकवचने सुप्रत्ययः भवति। सुप्रत्ययः भवति चेत् तत्र पुनः अग्रे किं भवति इति वयं पश्यामः। तत्र पश्यतु, यत्किमपि प्रातिपदिकं मकारान्तं भवति, यत्किमपि प्रातिपदिकं मकारान्तं भवति चेत् तत्र कश्चन नियमः अस्ति। तत्र कश्चन नियमः अस्ति। एतत् सूत्रं भवन्तः पश्यन्तु। एतत् सूत्रं बहु महत्त्वपूर्णमस्ति। अव्ययप्रकरणे इदं सूत्रमस्ति। कृन्मेजन्तः इति सूत्रं। कृन्मेजन्तः इति सूत्रं किं वदति इत्युक्ते तत्र कृत् म एच् अन्तः इति अस्ति। एतदपि अस्माभिः द्रष्टव्यं, कारणम् एतदपि हलन्तनपुंसकलिङ्गप्रकरणानन्तरम् अव्ययप्रकरणम् इति प्रकरणमस्ति, तत्र आगतः विषयः एषः। परन्तु एतस्य अध्ययनं कदाचित् न स्यात्। तेन कारणेन अहम् एतस्य विवरणं कुर्वन् अस्मि। तत्र पश्यतु, कृत् इति अस्ति। कृत् प्रत्ययाः कीदृशकृत्प्रत्ययान्तशब्दाः कृतन्तः? मकारान्त उत एच् वर्णान्तः। मकारान्तः उत एच् वर्णान्तः अर्थात् किं किमस्ति? एकं तु मकारान्तः शब्दः, अर्थात् यस्य कृत्प्रत्ययः कृतन्तशब्दः कीदृशकृत् म अन्ते भवति कृतन्तप्रातिपदिकम्। एच् इति यस्य अन्ते भवति तादृशकृतन्तप्रातिपदिकम्। सः शब्दः अव्ययं भवति, अव्ययनाम्ना ज्ञायते इति कृन्मेजन्तः। पश्यतु, अत्र मकारान्त उत एच् वर्णान्तः कृत्प्रत्ययः यस्य अन्ते विद्यते सः शब्दः अव्ययनाम्ना ज्ञायते इति अस्ति। मकारान्त उत एच् वर्णान्तः कृत्प्रत्ययः यस्य अन्ते विद्यते सः शब्दः अव्ययनाम्ना भवति। अत्र अस्माकं प्रकृतम् उदाहरणम् अस्ति। पश्यतु, म अन्ते भवति तादृशाः के कृत्प्रत्ययाः भवन्ति इति भवन्तः एकवारं पश्यन्तु। तत्र बहवः प्रत्ययाः भवन्ति। यथा उदाहरणाय नमुल् इति प्रत्ययः। एषः नमुल् इति प्रत्ययः कृत्प्रत्ययः। वयम् अग्रे पठामः। अहं किमर्थम् एतत् वदामि इत्युक्ते एतत् सर्वम् इदानीम् अग्रे अस्माकं पठनाय भवति। एते सर्वे प्रत्ययाः भवन्ति। तत् नमुल् इति प्रत्ययः भवति। नमुल् इति प्रत्यये अपि अम् इति अवशिष्यते। अम् इति अवशिष्यते। यदा भवन्तः रूपाणि जानन्ति
तत्र स्मारं स्मारम् इत्यादि प्रयोगः अस्ति। स्मारं स्मारम् अथवा उच्चैःकारम् इत्यादि प्रयोगः। स्मृ इति धातोः नमुल् प्रत्ययः भवति चेत् स्मारम् इति प्रयोगः भवति। उच्चैस् इति अव्ययः, तस्मात् कृ धातु, तस्मात् नमुल् प्रत्ययः भवति चेत् उच्चैः कारम् इति शब्दः भवति। एवं तत्र नमुल् प्रत्ययः म अन्ते अस्ति, तद् अव्ययं भवति। खमुञ् प्रत्ययः, खमुञ् प्रत्ययः, खमुञ् प्रत्ययः इति तस्यापि अन्ते किं भवति इत्युक्ते तत्र खम् इति अस्ति, तत्रापि मकारान्तः भवति। तत्र खमुञ् इति तत्र कृ खमुञ् भवति चेत् चोरं कारम् इति भवति। चोरं कारम् अम् इत्येव तत्रापि अवशिष्यते, अम् इत्येव तत्रापि अवशिष्यते। खमुञ् इति प्रत्ययः, खमुञ् इत्यत्रापि लशक्वदन्तिते खकारस्य लोपः भवति, तस्मात् अम् इति अवशिष्यते। तर्हि तत्र किं यदा उदाहरणाय चोर इति शब्दः, चोरशब्दात् कृ धातु, कृ धातोः पुनः खमुञ् प्रत्ययः भवति चेत् चोरं कारम् इति अव्ययं भवति। एतस्य प्रयोगः कथं भवति इति वयम् अग्रे पश्यामः। तुमुन् इति अपरः प्रत्ययः, तुमुन् इति भवन्तः वयम् इदानीं पठन्तः स्मः, तत्र कर्तुं द्रष्टुम् इत्यादि। कमुल् इति एकः प्रत्ययः, कमुल्, कमुल् इति प्रत्ययः। कमुल् इति प्रत्यये अपि तत्र किं भवति, तत्र पश्यतु, अम् इत्येव तत्रापि अवशिष्यते। कमुल् इत्यत्र क, तत्र पश्यतु, तत्र अप इति उपसर्गः लुप् धातु, तस्मात् तत्र लुप् प्रत्ययः। तर्हि अपलुपम् इति प्रयोगः भवति, अपलुपम् इति प्रयोगः भवति। एवं कानिचन उदाहरणानि तत्र दर्शितवान् अहं। यदा विभाजं, वि अनन्तरं भज प्लस् नमुल् इति विभाजम् इति अन्ते मकारः भवति, तदपि अव्ययं भवति। एवम् अन्ते यत् कृतन्तशब्दः अथवा कृतन्तशब्दः तस्य अन्ते यदि मकारः भवति तर्हि सः शब्दः अव्ययं भवति इति द्रष्टुं पठितुम् इत्यादि अव्ययम् इति वयं कथयामः। तस्य नियमः अस्ति इदं सूत्रं कृन्मेजन्तः। आनुषङ्गिकतया तत्र एच् इति विषयः अपि अस्ति। एचन्ताः कृत्प्रत्ययाः अपि कीदृशाः भवन्ति, एचन्ताः कृत्प्रत्ययाः अपि एवमेव अव्ययसंज्ञकाः भवन्ति इति तस्यापि तत्र एवमस्ति। तत्र एकक्षणम्, एजन्ताः इति शब्दाः तत्र केचन सन्ति, दत्ताः सन्ति। तुमर्थे सयसेन से असेन् केसेन् इत्यादि एकं दीर्घं सूत्रमस्ति। तत्र एजन्ताः प्रत्ययाः भवन्ति। यदा उदाहरणाय तत्र पा धातोः शद्ध्यै इति भवति, अत्र ऐकारः अस्ति अन्ते, एजन्तशब्दः, तस्मात् तत्र विबध्यै इति अव्ययं भवति। यस्मात् यस्य अन्ते ए ओ ऐ औ एते वर्णाः भवन्ति, तत्र तु किं भवति, तत्र तु अव्ययसंज्ञा भवति इति कृन्मेजन्तः इति। कृन्मेजन्तः अर्थात् मकारान्त अनन्तरं तत्र पुनः एजन्त, एतयोः द्वयोः कृदन्तशब्द, एतयोः द्वयोः प्रत्ययोः यथा परिस्थितौ अन्ते स्थितौ तत्र ते शब्दाः अव्ययसंज्ञकाः भवन्ति इति एकवारम् एतत् भवन्तः नोट् कृत्वा स्थापयन्तु। मकारान्तः उत एजन्ताः एच् वर्णान्तः कृत् प्रत्ययः यस्य अन्ते विद्यते सः शब्दः अव्ययनाम्ना ज्ञायते इति अस्ति। अर्थात् अव्ययम् इति भवति, तेषाम् अव्ययसंज्ञा भवति इत्यर्थः। तत्र एतद् भवन्तः इदानीं ज्ञातवन्तः इति मन्ये। तर्हि तत्र पश्यामः वयम्, इदानीं वयम् अस्माकं प्रकृतम् अनुसरामः। तर्हि अत्र अव्ययसंज्ञा अभवत्। द्रष्टुम् अनन्तरं सु इति भवति। अत्र अनेन सूत्रेण अत्र द्रष्टुम् इति प्रातिपदिकं मान्तम् मान्तम् अस्ति अत्र, तेन कारणेन एतस्य अव्ययसंज्ञा भवति। यदि अव्ययसंज्ञा भवति चेत् अन्यविभक्तिकार्याणि न भवन्ति, साक्षात् तस्य सुप्रत्ययस्य वा यस्य कस्यापि सुप्रत्ययस्य लोपः भवति। तदर्थमपि एकं सूत्रमस्ति। यत्र अव्ययसंज्ञा भवति तत्र पश्यतु, इदं सूत्रमपि नोट् कुर्वन्तु। यत्र अव्ययसंज्ञा भवति तत्र अव्ययात् आप्सुपः,
अव्ययात् आप्सुपः इति सूत्रमस्ति। अव्ययात् आप्सुपः इति सूत्रम्। अर्थात् अव्ययात् परस्य आप प्रत्ययानां सुप् प्रत्ययानां च लुक् भवति इति। लुक् भवति चेत् इत्युक्ते लुक् भवति चेत् लुक् लोपः भवति इत्यर्थः। अव्ययात् परस्य यत्र अव्ययसंज्ञा अस्ति तस्मात् परस्य आप प्रत्ययस्य प्रत्ययानां सुप् प्रत्ययानां च लुक् भवति इत्यर्थः। लुक् लोपः भवति इत्यर्थः। तर्हि अत्र अव्ययसंज्ञा अस्ति, अव्ययसंज्ञा अस्ति इति कृत्वा अत्र सुप् प्रत्ययस्य तत्र लोपः भवति। तर्हि एवमेव भवति, द्रष्टुम् इति रूपं भवति। तर्हि तत्र उदाहरणं पूर्णं किमस्ति? तत्र एवमस्ति, कृष्णं द्रष्टुं याति इति उदाहरणमस्ति। एतदेव तत्र उदाहरणमस्ति। कृष्णं द्रष्टुं याति इति उदाहरणमस्ति। इदानीम् एतस्य पूर्णप्रक्रिया भवन्तः ज्ञातवन्तः इति मन्ये। अर्थात् पूर्णविवरणम् अत्र एतस्मिन् विषये पूर्णविवरणम् इदानीं कृतं। दृश्यधातोः कथं द्रष्टुम् इति पर्यन्तं रूपसिद्धिः भवति इति विवरणम् इदानीम् अत्र मया प्रतिपादितं। भवन्तः एतत् सम्यक् ज्ञातवन्तः इति मन्ये। तर्हि पश्यतु, एवं तस्य पूर्णविवरणमस्ति। दृश्यतुं दृ आ एवमेवं दृश्यतुम् एतत् द्रष्टुं। कृष्णं द्रष्टुं याति। याति इति क्रियार्था क्रिया। का क्रिया अस्ति तत्र? द्रष्टुम् इति क्रियानिमित्तं तत्र याति इति क्रिया भवति इति तत्र उदाहरणम्। इति एतद् उदाहरणमस्ति, तुमुन् इत्यस्य उदाहरणमस्ति। तुमुन् इत्यस्य उदाहरणमस्ति। यदा अन्यानि अपि तुमुन् इत्यस्य उदाहरणानि भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, अत्र भवन्तः द्रष्टुं शक्नुवन्ति, पठितुं शक्नुवन्ति। तत्र कानिचन अन्य उदाहरणानि अपि तत्र दत्तानि सन्ति। उपकर्तुं प्रियं वक्तुं कर्तुं स्नेहमकर्त्रिमं सज्जनानां स्वभावोऽयं केनेन्दु शिशिरीकृतः इति श्लोकः। तत्र तुमुन् प्रयोगाः यथेष्टं सन्ति, भवन्तः द्रष्टुं शक्नुवन्ति। उपकर्तुं प्रियं वक्तुं कर्तुं स्नेहमकर्त्रिमम् इति। पश्यतु, एतदस्ति रामायणस्य कश्चन एकः श्लोकः अत्र दत्तः अस्ति। वाल्मीकि नारदं प्रति पृच्छति, किम् एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं विधं नरम् इति। कोन्नस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इति रामायणे वाल्मीकि नारदं पृच्छति खलु। अर्थात् कः अस्ति विश्वे सर्वगुणपुरुषोत्तमः इति। तर्हि अन्ततो तु एवं पृच्छति, एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं विधं नरम् इति ज्ञातुम् इति अस्ति। तत्र तुमुन् प्रत्ययस्य कानिचन विशेषाः तत्र इदानीम् उच्यते। कारणं सर्वेभ्यः धातुभ्यः भवति। अयम् आर्धधातुकप्रत्ययः अस्ति। तत्र द्विप्रकारकाः प्रत्ययाः भवन्ति। सार्वधातुकाः प्रत्ययाः, अनन्तरम् आर्धधातुकाः प्रत्ययाः इति भवन्ति। तत्र तुमुन् इति प्रत्ययः आर्धधातुकप्रत्ययः अस्ति। यस तिङ् प्रत्ययः, अनन्तरं शकारः इत् भवति, षित् प्रत्ययः च सार्वधातुकप्रत्ययं भवति। अर्थात् तिङ्षित् सार्वधातुकम् इति अस्ति। आर्धधातुकं शेषः, तिङ् प्रत्ययः, शकारः इत् भवति, षित् भवति। तौ द्वौ प्रत्ययौ किं भवति? सार्वधातुकप्रत्ययः। अन्य सर्वम् आर्धधातुकप्रत्ययः। आर्धधातुकप्रत्यये परे यानि गुणकार्याणि उच्यन्ते तानि सर्वाणि धातोः भवन्ति। यदा आर्धधातुकप्रत्ययं परे सार्वधातुक अर्धधातुकयोः इति गुणः इत्यादिकं भवति। तुमुन् प्रत्ययस्य इडागमः भवति, इट् भवति। तदपि दर्शयामि अहं। नकारस्य अनुनासिकस्य उकारस्य च इत्संज्ञा भवति। एतदहम् उक्तवान्। तुमुन् इत्यत्र नकारस्य, अनन्तरम् अनुनासिकस्य उकारस्य च इत्संज्ञा भवति। प्रयोगे तुम् इति श्रूयते। तुमुन्नब्दं शब्दस्वरूपम् अव्ययसंज्ञकं भवति। अतः ततः विभक्तयः न श्रूयन्ते। तदपि अस्माभिः दृष्टं। तद्विभक्तयः न श्रूयन्ते। किमर्थम्? अव्ययादाप्सुपः इति नियमानुसारं तत्र विभक्तिप्रत्ययस्य तत्र लोपः भवति। रैट्? एतावद् एतस्य टिप्स् इति वदति। अर्थात् किं वदति? तुमुन् इत्यस्य टिप् अस्ति एतत् सर्वं।
प्रक्रियां पश्यामः। यदा यदा किञ्चित् एवं कौतुकाय किञ्चित् दर्शयामि। यदा क्रियार्थायां क्रियायां भविष्यति अर्थे तत्र पश्यामः। अत्र पश्यतु, गोपी कथम् एतस्य भवति। गोपी गच्छति, अनन्तरं वेणुवादनं शृणोति। गोपी गच्छति, वेणुवादनं शृणोति। अत्र कथं भवति एतद् वाक्यं? गोपी वेणुवादनं श्रोतुं गच्छति। गोपी वेणुवादनं श्रोतुं गच्छति। तर्हि अत्र गमनक्रिया श्रवणक्रिया निमित्तं। गमनक्रिया श्रवणक्रिया निमित्तं, क्रियार्था क्रिया। गमनक्रिया क्रियार्था क्रिया अस्ति, रैट्? तर्हि श्रोतुं गच्छति इति भवति। भवन्तः पठन्तु, एकं वाक्यं पठतु किञ्चित् उत्साहवर्धनाय। भवन्तः मैक् आन् कृत्वा पठन्तु कोऽपि। भक्तः काशीं गच्छति, भक्तः गङ्गायां स्नाति, भक्तः गङ्गायां स्नातुं पश्यतु, काशीं अत्र भक्तः गङ्गायां स्नातुं काशीं गच्छति। अर्थात् गमनक्रिया। किमर्थं गङ्गां गच्छति? भक्तः स्नातुं गच्छति, स्नातुं गच्छति। तर्हि तत्र गमनक्रिया स्नानक्रिया निमित्तं। तत्र एवमस्ति, यदि समानः कर्ता तदा इच्छार्थकधातूनां प्रयोगे अपि एवं भवति। एतद् वयम् अग्रे पश्यामः। एतद् अस्माकम् अग्रिमः विषयः अस्ति। इच्छार्थकधातूनां प्रयोगे तत्रापि अयं प्रयोगः भवति। इदानीं केवलम् एतत् टिप्स् अत्र भवतां किञ्चित् लाभाय उक्त्वा अन्यदहं दर्शयामि। यदा यदा समये कदाचित् कौतुकं भवति अग्रे किमस्ति तत्र, कारणं तद् ब्लाक् अण्ड् वैट् नास्ति खलु, कलर् अस्ति। अत्र टेक्स्ट् दृश्यते, तद् ब्लाक् अण्ड् वैट् अस्ति। सर्वदा प्रथमकक्षायाः द्वितीयकक्षायाः टेक्स्ट् मनोरञ्जकं भवति। किमर्थं? तत्र वर्णाः भवन्ति। दशमकक्षा टेक्स्ट् वर्णयुक्ताः न भवन्ति। तत् वस्तुतः ब्लाक् अण्ड् वैट् भवति। तत्र यत्र ब्लाक् अण्ड् वैट् मध्ये भवता अधिकरुचिः न भवति, तेन अहं जानामि। परन्तु यदा यदा समयानुकूलं तद् टिप्स् अहं दर्शयित्वा गच्छामि। इदानीं न दर्शयामि, तद् सस्पेन्स्। प्रतिदिनम् आगच्छतु, प्रतिदिनं दर्शयामि। तर्हि अग्रिमम् अस्ति तत्र न्वल्। नुल् इति अस्ति तत्र, नुल् प्रत्ययः। नुल् प्रत्ययस्य विषयः अस्ति तत्र, समानार्थे भवति नुल् प्रत्ययः। तुमुन् इत्यर्थे एव नुल् प्रत्ययः अपि भवति। तत्र एवं तस्य आशयः पश्यामः वयं। तत्रापि एवमेव दृशधातोः पुनः तत्र किं भवति? दृशधातोः एव रूपं भवति। दृशधातु उदाहरणाय कृष्णं दर्शको याति इति अस्ति। तत्र दर्शकः इति कर्तृर्थे अस्ति दर्शकः इति। तस्मात् तत्र कृष्णम् इति तत्र द्वितीया फलाश्रयः कर्म इति कृत्वा कृष्णं दर्शकः इति कर्ता अस्ति इति कृत्वा पुनः दर्शकेन इति न। तत्र किमर्थं? कप् प्रत्ययः, तत्र यः प्रत्ययः अस्ति सः कर्तृर्थे अस्ति, व्यापाराश्रयः अस्ति। कर्ता तत्र अभिहितः। दृशधातोः कः प्रत्ययः? कः प्रत्ययः अस्ति अत्र? नुल् प्रत्ययः। नुल् प्रत्यये नकारस्य लोपः भवति, चुटु। नकारस्य लोपः भवति, लकारस्यापि लोपः भवति, लकारस्यापि लोपः भवति। तर्हि किं भवति? क्षम्यताम्, तत्र एतस्यापि लोपः भवति। तर्हि दृश् अनन्तरं किं भवति? वु इति भवति। दृश वु इति भवति। ये नवीनाः सन्ति तेषां कृते एकं सूत्रं दर्शयामि, एकवारमेव दर्शयामि, अनन्तरं भवता स्मरणे स्थापनीयम्। एतदेकं सूत्रमस्ति, युवोरनाकौ इति एकं सूत्रमस्ति। यु अनन्तरं वु, एतयोः स्थाने अन अनन्तरम् अक आदेशः भवति। पश्यतु, अङ्गात् परस्य आदौ विद्यमानस्य यु इत्यस्य अन आदेशः वु इत्यस्य अक आदेशः भवति इति नियमः। यु इत्यस्य स्थाने अन इति आदेशः भवति, वु इत्यस्य स्थाने अक इति आदेशः भवति। तत्र अस्ति युवोरनाकौ इति अस्ति, युवोरनाकौ इति तत्र भवति। तर्हि तत्र वु इत्यस्य स्थाने कः आदेशः भवति? वु इत्यस्य स्थाने कः भवति आदेशः? अक इति आदेशः भवति।
अक इति आदेशः। तर्हि अक इति भवति। दृश अक इति भवति। दृश अक इति तिष्ठति तत्र। तर्हि दृश अक इति तिष्ठति चेत् तत्र एवमस्ति, इतोपि एकः नियमः अस्ति, तदपि दर्शयामि अहम्। एतत् सर्वं सामान्यसूत्राणि वयं पूर्वं पठितवन्तः, परन्तु नवीनाः सन्ति तेषां कृते। एतत् सूत्रमस्ति पुगन्तलघूपतस्य इति एकं सूत्रमस्ति। पश्यतु, सार्वधातुके आर्धधातुके च प्रत्यये परे पुक् अन्तस्य तथा लघु उपथस्य अङ्कस्य गुणः भवति। उपधा इत्युक्ते तत्र भवन्तः जानन्ति अन्तिमवर्णात् पूर्ववर्णः उपधा भवति। तत्र एवमस्ति, अन्तिमवर्णात् पूर्वं तत्र यदि सार्वधातुकः प्रत्ययः परे अस्ति चेत्, अत्र आर्धधातुकप्रत्ययः परे अस्ति, उभयमपि सार्वधातुके परे अथवा आर्धधातुके परे उभयदापि चलति। तत्र अक इति आर्धधातुकप्रत्ययः परे अस्ति। अनन्तरं दृशधातु अस्ति। दृशधातोः उपधा नाम किमस्ति? अलोन्त्यात् पूर्व उपधा। अन्तिम अल् वर्णः, अन्तिम अल् वर्णात् पूर्ववर्णः उपधा। तर्हि अत्र ऋकारः उपधा अस्ति। अयं लघु अस्ति, गुरु नास्ति, ह्रस्वः वर्णः, तेन कारणेन लघु अस्ति। लघु उपथः अस्ति। अत्र लघुपथस्य गुणः भवति इत्यर्थः। अत्र ऋ इत्यस्य गुणः भवति चेत् ऋ इत्यस्य गुणः भवति, अर्थात् लघुपथगुणः इति भवति। लघुपथगुणः भवति चेत् तत्र किं भवति? तत्र एवं भवति। किं भवति? गुणः भवति दर्श इति भवति। किमर्थं? ऋ इत्यस्य गुणः भवति चेत् अर् इति भवति। उरण्ड्रपरः, उरण्ड्रपरः इति सूत्रं भवन्तः स्मरन्ति। उरण्ड्रपरः इत्यस्य आधारेण तत्र उरण्ड्रपरः इति सूत्रस्य आधारेण तत्र रपरत्वं भवति। तर्हि दर्श अनन्तरम् अक। इदानीं दर्श अक दर्शक इति वर्णमेलनं भवति। दर्शक, तस्मात् प्रथमा कृत्तद्धितसमासाश्च इति सूत्रेण तत्र प्रातिपदिकसंज्ञा भवति चेत् दर्शक सु इति प्रथमा एकवचनप्रत्ययः सु। दर्शक सु प्रत्ययस्य ऋत्वे विसर्गे ससजुषोरुः इति ऋत्वं, करवसानयोर्विसर्जनीयः इति विसर्गः। एतत् सर्वं प्राथमिकः विषयः, अत्र विवरणं न करिष्यामि। दर्शकः इति भवति। दर्शकः इति भवति। इति अत्र तु अव्ययविषयः नास्ति, कारणं तत्र अक इति अस्ति खलु अन्ते। अत्र मान्तत्वं वा एचन्तत्वं वा नास्ति, तेन कारणेन अत्र अव्ययसंज्ञा तु न भवति। अव्ययसंज्ञा न भवति इति कृत्वा अत्र किं नास्ति? अत्र अव्ययसंज्ञा तु न भवति। तर्हि दर्शकः इति भवति। कृष्णं दर्शको याति इति। कृष्णम् इति तत्र कर्म, दर्शकः इति कर्ता, याति इति क्रियापदम्। तर्हि याति, कृष्णं दर्शको याति इत्युक्ते यः कृष्णं द्रष्टुं याति इत्येव अर्थः। कृष्णं दर्शको याति इत्युक्ते कृष्णं द्रष्टुं याति इत्येव अस्ति तत्र तस्य आशयः। एकक्षणं, तत्र एवम् अस्ति। तर्हि एतेन सह वयम् एतस्य इतोपि एकवाक्यम् अस्माकं चर्चायाः अस्ति, परन्तु तस्य वाक्यस्य विवरणाय मम वासरूपो अस्त्रियाम् इति सूत्रस्य विवरणं किञ्चित् करणीयं भवति। तेन कारणेन तं विषयम् अग्रिमवाक्यम् अत्र पश्यतु। अत्र वासरूपेण त्रिजातयो न पुनर्नुलुप्तेः इति एकं वाक्यम्। एतस्य विवरणम् अहं श्वः अस्मिन् वर्गे करिष्यामि। एतेन सह वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखं भवेत्। शान्ति शान्ति शान्ति। धन्यवादः। मिलामः वयं श्वः प्रातःकाले सार्धनववादने। धन्यवादः महोदय।